केशवं रामनारायणं कृष्णदामोदरं वासुदेवं भरे श्रीधरं माधवं गोपितावल्लभं जानकीनायकं रामचन्द्रं भरे अद्भुतं केश अच्युतं केशवं सत्यभा माधवं माधवं श्रीधरं राधिकाराधिकम् इन्दिरा मन्दिरं चेतसा सुन्दरम् देवलं नन्दसं ने अच्युतं केश संति में शिने चक्रिणी रुक्णी रागिने जानकी जाने वल्लवी वल्लवायात्मे कौस विध्वस राम श्रीपते हरि कृष्णगोविन्दये रामनारायणं श्रीपदेवासुदेवाजितश्रीवे अच्युतानन्दये माधवादो शयं द्वारकानाय पन्द्रौपदी रक्षत अच्युतं केशवं रामनारायणं कृष्णदानो तस्य तया शोभितो गजकारण्युपुण्यताकारण ब्रह्मणीलातो वानरे सेवितो गच्छ सम्पूजितो राजपात्र ब्रह्म अच्युतकेशवं नाम नारायणं ना। कृष्णदाय

ुपल्लसद्विग्रहं वन्यया मालया यो विरोहस्थलं लोयितां नियो द्वारिजाक्षं भजे अच्युतं केशवन् रामनारायणं कुञ्चितैकुन्तल राजमानानन्दं रत्नमलिलकुण्डलं कण्डयो आयुधेयुरकणं प्रोज्वलं किञ्चिणीमध्युलं श्यामलं कम्बरे प्रच्यं नाम रामनारायणं कृष्णदामोदरं वासुदेव अच्युतश्चाशकं य पठेतिष्ठतं प्रेमतः प्रत्यहं पुरुषस्सृहं रुद्रतस् सुन्दरं करुविश्वं मनस्तस्य वश्यो वासुदेव हरिश्री शंकरचार्य अशुकाष्टम संपूर्णं कृष्ण भगवा धन्यवाद